हरे कृष्णा नारायणीयम 3వ దశకము భక్తి స్వరూప వర్ణనము భక్తి కే ప్రార్థన పటంతో నామని ప్రమద భరసింధో నిపతితాః స్మరంతో రూపంతే వరత కథయంతో గుణ చరంతో ఏ భక్ त्वयि खलु रमन्ते परममो अहं धन्यान् मन्ये समधिगतसर्वाभिलषितान् कृष्णा गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽपि अनासक्तं चित्तम् भवति बत विष्णो कुरु दयां भवत भवत्पादाम्भोज स्मरणरसिको नाम निवहान् अहं गायं गायं कुहचन विवत्स्यामि विजने कृष्ण कृपा ते जाता चेत् किमिव न हि मह्यं तनुभृतां मदीयक्लेशौघ प्रशमनदशानामकियती न के के लोकेस्मिन् अनिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ताः सुखगतिमसक्ता विदधते कृष्ण <coughs> मुनि प्रौढ़ूढ़ा जगति खलु गूढ़ात्मगत भवत्दोज स्मरण विरुजो नारद मुखा चरती शैर सतत परिनिर्भात परची सदानन्दाद्वैत प्रसरपरिमग्नाः किमपरं कृष्णा भवद्भक्तिस्फीता भवतु मम सैव प्रमश प्रशमये अशेषक्लेशौघम् न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव च वचनं नैगमवचो भवेन्मिथ्यारध्या पुरुषवचनप्रायमखिलं कृष्ण